ॐ ह्रीं नमो भगवते कामदेवाय। यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा। मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तु ते। स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः। नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तु ते। ह्रीं नमो भगवते कामदेवाय। यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय। यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषि स्कन्धो नमोऽस्तु ते। पतिसाध्यकरोशेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय। यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तु ते। तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय। यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय। यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। मोहयतु स्वाहा। ॐ नमयते। ॐ ह्रीं नमो भगवते कामदेवाय। यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा। मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तु ते। स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः। नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तु ते। ह्रीं नमो भगवते कामदेवाय। यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय। यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषि स्कन्धो नमोऽस्तु ते। पतिसाध्यकरोशेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय। यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तु ते। तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय। यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तु ते।
ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा मोहयतु स्वाहा ॐ नमयते। ॐ ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा। मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तु ते। स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तु ते। ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषि स्कन्धो नमोऽस्तु ते। पतिसाध्यकरोशेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तु ते। तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा मोहयतु स्वाहा ॐ नमयते। ॐ ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा। मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तु ते। स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तु ते। ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषि स्कन्धो नमोऽस्तु ते। पतिसाध्यकरोशेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तु ते। तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि
यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा ॐ नमयते। ॐ ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तु ते। स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तु ते। ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषि स्कन्धो नमोऽस्तु ते। पतिसाध्यकरो शेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तु ते। तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा ॐ नमयते। ॐ ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा। मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तु ते। स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तु ते। ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषि स्कन्धो नमोऽस्तु ते। पतिसाध्यकरो शेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तु ते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तु ते।
तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा मोहयतु स्वाहा। ॐ नमयते। ॐ ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा। मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तुते। स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तुते। ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषि स्कन्धो नमोऽस्तुते। पतिसाध्यकरो शेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तुते। तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा मोहयतु स्वाहा। ॐ नमयते। ॐ ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा। मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तुते। स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तुते। ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषि स्कन्धो नमोऽस्तुते। पतिसाध्यकरो शेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि
यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तु ते तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा ॐ नम इति ॐ ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तु ते स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तु ते ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषि स्कन्धो नमोऽस्तु ते पतिसाध्यकरोशेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तु ते तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा ॐ नम इति ॐ ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तु ते स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तु ते ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषि स्कन्धो नमोऽस्तु ते
पतिसाध्यकरो शेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तुते। तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा मोहयतु स्वाहा। ॐ नमयते। ॐ ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा। मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तुते। स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तुते। ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषिस्कन्धो नमोऽस्तुते। पतिसाध्यकरो शेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तुते। तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा मोहयतु स्वाहा। ॐ नमयते। ॐ ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा। मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तुते। स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तुते। ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा। सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तुते। ॐ नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि
यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषिस्कन्धो नमोऽस्तु ते पतिसाध्यकरोशेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तु ते तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा ॐ नमयते ॐ ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यति तं तं मोहयतु स्वाहा मोहिन्युवाच सर्वेन्द्रियाणां प्रवरं विष्णोरशं च मानसं तदेव कर्मणां बीजं तद्भूतं नमोऽस्तु ते स्वयमात्मा हि भगवान् ज्ञानरूपो महेश्वरः नमो ब्रह्मजगत्स्रष्ट्या स्तव अद्भुत नमोऽस्तु ते ह्रीं नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा सर्वाजिजगज्जेता जीव जीव मनोहरा रतिबीजरति स्वामिन् रतिप्रिय नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशे भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा यशोदधिष्ठानाय यत्प्राणाधिकप्रियं योनिदच्चेषु शास्त्र योषिस्कन्धो नमोऽस्तु ते पतिसाध्यकरोशेष रूपाधारगुणाश्चर्या सुगन्धिवातसचिव मधुमित्र नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा अकृपायुषे तेनास्तेषां ज्ञानविनाशनम् अनूहरूपरूपभक्तेषु कृपासिन्धु नमोऽस्तु ते तपस्विनां तपस्यां च विघ्नबीजावलीलया मनस्सकामं मुक्तानां कर्तुं शक्त नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा तपसाध्याराधराश्च सदैवं पञ्चभोक्तिकाः पञ्चेयकृताधार पञ्चबाण नमोऽस्तु ते ॐ नमो भगवते कामदेवाय यस्य यस्य दृशो भवामि यस्य यस्य मम मुखं पश्यन्ति तं तं मोहयतु स्वाहा ॐ नमयते।